शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। या कुन्देन्दुतुषारहारधवलः या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिदेवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायणमहामालारत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसादासीत् साक्षाद् रामायणात्मना। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। साकेते शरदिन्दुकुन्दधवले सौधे महामण्डपे पर्यस्तागरु धूपदीपललिते कर्पूरदीपोज्ज्वले सुग्रीवाङ्गदजाम्बवत्परिवृतं सौमित्रिणा सेवितं लीलामानुषविग्रहं रघुवरं रामं भजे श्यामलम्। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः। सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमधुर्गणेभ्यः। तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्च वधं निशामयध्वम्। శ్రీమద్ వాల్మీకి రామాయణం బాలకాండ తృతీయ సర్గ కావ్య సంక్షేపము. శ్రుత్వా వస్తు సమగ్రం తద్ధర్మాత్మా ధర్మసంహితం వక్తమన్వేషతే భూయో యద్వృత్తం తస్య ధీమతః. ఉపస్పృశ్యోదకం సమ్యగ్ మునిః స్థిత్వా కృతాంజలిః ప్రాచీనాగ్రేషు దర్భేషు ధర్మేణాన్వీక్షతే గతిం. రామలక్ష్మణసీతాభిరాజ్ఞా దశరథేన చ సభార్యేణ సరాష్ట్రేణ యత్ప్రాప్తం తత్ర తత్వతః. హసితం భాషితం చైవ గతిర్యా యచ్చచేష్టితం తత్సర్వం ధర్మవీర్యేణ యథావత్ సంప్రపశ్యతి. స్త్రీ తృతీయేన చ తథా యత్ప్రాప్తం చరతా వనే సత్యసంధేన రామేణ తత్సర్వం చాన్వవేక్షితం. తతః పశ్యతి ధర్మాత్మా తత్సర్వం యోగమాస్థితః. పురా యత్తత్ర నిర్వృత్తం పాణావామలకం యథా తత్సర్వం తాత్వతో దృష్ట్వా ధర్మేణ సమహాద్యుతిః. అభిరామస్య రామస్య చరితం కర్తుముద్యతః. कामार्धगुणसंयुक्तं धर्मार्धगुणविस्तरम् समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरम्। स यथा कथितं पूर्वं नारदेन महर्षिणा रघुनाथस्य चरितं चकार भगवान् ऋषिः। जन्म रामस्य सुमहद्वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलताम्। चित्रकथाश्चान्या विश्वामित्रसमागमे जानक्याश्च विवाहं च धनुषश्च विभेदनम् राम राम विवादं च गुणान् दाशरथेस्तदा तथा रामाभिषेकं च कैकेय्या दुष्टभावताम् विघातं चाभिषेकस्य रामस्य विवासनम् राज्ञः शोकविलापं च परलोकस्य चाश्रयम् प्रकृतीनां विषादं च प्रकृतीनां विसर्जनम् निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनम् भरद्वाजाभ्यनुज्ञाच्चित्रकूटस्य दर्शनम् वास्तुकर्मविवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियाम् पादुकाग्र्याभिषेकं च नन्दिग्रामनिवासनम् दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेनापि सङ्गतिम् अनसूया नमस्यां च अङ्गरागस्य चार्पणम् अगस्त्य दर्शनं चैव जटायोरभिसङ्गमम् पञ्चवट्याश्च गमनं शूर्पणख्याश्च दर्शनम् शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोरुत्थानं रावणस्य च। मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणम् कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं शबरीदर्शनं चैव हनूमद्दर्शनं तथा विलापं चैव पम्पायं राघवस्य महात्मनः ऋष्यमूकस्य गमनं सुग्रीवेण समागमम् प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहम् वालिप्रमथनं चैव सुग्रीवप्रतिपादनम् ताराविलापं समयं वर्षरात्रनिवासनम् कोपं राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्तापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनम् प्रायोपवेशनं चापि सम्पातैश्चैव दर्शनम् पर्वतारोहणं चैव सागरस्य च लङ्घनम् समुद्रवचनाच्चैव मैनाकस्यापि दर्शनम् राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनम् सिंहिकायाश्च निधनं लङ्कामलयदर्शनम् रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् आपान्नभूमिगमनमवरोधस्य दर्शनम् अशोकवनिकायानां सीतायाश्चापि दर्शनम् राक्षसीतर्जनं चैव त्रिजटा स्वप्नदर्शनम्। विज्ञानप्रदानं च सीतायाश्चाभिभाषणम् मणिप्रदानं सीतायाः वृक्षभङ्गं तथैव च राक्षसी विद्रवं चैव किङ्कराणां निबर्हणम् ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनम् प्रतिप्लवनमेवाथ मधूनां हरणं तथा राघवास्व्यासनं चैव मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनम् प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गं वधोपायनिवेदनम् कुम्भकर्णस्य निधनं मेघनादनिबर्हणम् रावणस्य विनाशं च सीतावाप्तिमरे पुरे। विभीषणाभिषेकं च पुष्पकस्य निवेदनम् अयोध्यायाश्च गमनं भरतेन समागमम् रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चिद्रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे तृतीयः सर्गः। శ్రీమద్ వాల్మీకి రామాయణం బాలకాండ తృతీయ సర్గలోని సంస్కృత శ్లోకాలకు తెలుగు వివరణ. బ్రహ్మదేవుని సూచన మేరకు వాల్మీకి రామాయణ రచనకు పూనుకున్నాడు. నారద మహర్షి చెప్పిన రామచరితను గుర్తు చేసుకున్నాడు. సంపూర్ణంగా నారదుడు వివరించాడా, లేక ఇంకా తెలుసుకోవలసినది ఉన్నదా అని ఆలోచించాడు. దర్భాసనం మీద తూర్పు ముఖంగా కూర్చొని ఆచమనం చేసి శ్రీరాముని మనసులో ధ్యానం చేసుకున్నాడు. బ్రహ్మ ఇచ్చిన వరంతో మరియు ఆయన యొక్క తపోబలంతో శ్రీరాముని గమనం మీద దృష్టి నిలిపాడు. యోగ దృష్టిలో శ్రీరాముడు, సీత, దశరథుడు, శ్రీరాముని తల్లులు, మంత్రులు, ప్రజలు, గురువులు, వారి మాటలు, ఏమి మాట్లాడారో, ఎలా మాట్లాడారో, ఎలా నవ్వారో, మనసుల్లో తలచినవి, వారి ఆలోచనలు, ఎలా నడిచారో ఆ దారులు, సీతారామ లక్ష్మణుల వనవాసం, వారు తిరిగిన ప్రదేశాలు, అక్కడ కలిసిన వారి వివరం, ఎక్కడ నివసించారు, ఆ విషయాలన్నింటినీ ఆమూలాగ్రం తెలుసుకున్నాడు. శ్రీరామ చరిత్ర ఆసాంతం చేతిలో ఉన్న ఉసిరికాయ ఎంత స్పష్టంగా కనిపిస్తుందో అంత స్పష్టంగా రాఘవుని చరిత వాల్మీకి మహర్షికి కళ్లకు కట్టినట్టుగా కనబడింది. వాల్మీకి మహర్షి తాను చూచినది చూచినట్టుగా, దర్శించినది దర్శించినట్టుగా రామచరిత్రను యథాతథంగా గ్రంథస్థం చేశాడు. అది రామాయణ మహాకావ్యంగా రూపుదిద్దుకుంది. నాలుగు పురుషార్థాలైన ధర్మార్థ కామ మోక్షాలను అన్నిటినీ గుదిగూర్చి, ధర్మాన్ని ప్రధానంగా ప్రకాశింపజేస్తూ, సీతాదేవి మహత్వ చరితంగా, దశశిరస్సుని వధగా వర్ణించాడు. ఈ కావ్యంలో శ్రీరాముని జననం, ధర్మనిరతి, పరాక్రమము, సౌందర్యము, సౌశీల్యము, సహనము, సత్యసంధత అన్నీ మధురంగా వర్ణించాడు. రామలక్ష్మణులు విశ్వామిత్రుని వెంట వెళ్ళేటప్పుడు చెప్పిన కథలు, శివధనుర్భంగము, సీతారామ కళ్యాణము, పరశురామ రామ సంవాదము, రాముని యవరాజ్య పట్టాభిషేకము, దాని భంగము, వనవాస ప్రయాణము, అయోధ్య ప్రజల దుఃఖం, దశరథుని నిర్యాణము అన్నీ కళ్లకు కట్టినట్టుగా వివరించాడు. భరతుని వాదన, రాముని ధర్మబోధ, పాదుకా పట్టాభిషేకం చెప్పాడు. విరాధుని వధ, సీతా అనసూయ ముచ్చట్లు, చిత్రకూట నివాసం వివరించాడు. దండకారణ్యంలో గోదావరీ తీరాన పర్ణశాలలో నివసించడం, శూర్పణఖను విరూపి గావించడం, ఖరదూషణుల వధ వివరించడం జరిగింది. జనస్థానంలో జరిగిన రాక్షస వధను సాకుగా మారీచుని సాయంతో రావణుడు జానకి అపహరణ, జటాయు యుద్ధం, రామలక్ష్మణులు సీతకై వెదుకులాట, గాయాలతో ఉన్న జటాయువు రావణ విషయము తెలిపి మరణించడం, పక్షిరాజుకు అంత్యక్రియలు, కబంధుని శాప విముక్తి, శబరి దర్శనం, హనుమద్ దర్శనం, సుగ్రీవ మైత్రి, వాలి వధ, సీతాన్వేషణ, రాముడిచ్చిన ఉంగరంతో హనుమ సముద్ర లంఘనం, మైనాక దర్శనం, సురసపై గెలుపు, సింహిక వధ వర్ణించాడు. లంకిణిని గెలిచి రాత్రివేళలో లంకాప్రవేశం, సీతా దర్శనం, రావణుని చూచుట, త్రిజటా స్వప్నం, అక్షకుమారుని సహా పెక్కుమంది రాక్షసుల వధ, రావణ సభలో హనుమ సంవాదం, లంకా దహనం, తిరిగి వచ్చి శ్రీరామునికి సీతజాడ చెప్పడం, సుగ్రీవుని వానర సైన్య సహాయంతో యుద్ధ సన్నాహాలు, విభీషణ శరణాగతి, సముద్రుడు చెప్పిన సలహాతో సేతుబంధనం, లంక ధ్వంసం, కుంభకర్ణ మేఘనాథ రావణ వధ, విభీషణ పట్టాభిషేకం, సీతాదేవిని గ్రహించి అయోధ్య చేరిక, శ్రీరామ పట్టాభిషేకం విషయాలన్నింటినీ విమరిస్తూ రామాయణ రచనను వాల్మీకి మహర్షి పూర్తి చేశాడు. స్వస్తి.